अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा भूमिर्धेनुर्धरणे पद्मऊरो पद्माक्षे पद्मसम्भवे भजस्व पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्य श्वाजादिगोरथम् भवति माता युष्मन्दं करोतु माम् चन्द्राभां लक्ष्मीमेषाणां सूर्याभां श्रियमेश्वरी सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेयसोमं पिबति वृत्रः सोमं धनस्य सोमिना मह्यं ददातु सोमिने क्रोधो न समात्सर्यन्न लोभो नाशुभामते भवन्ति कृतपुण्यानां भक्तानां श्रीशोक्तं जपेत् सदा शन्तु ते विभावर्दिवा अभ्रस्य विद्युतः हन्तु सर्वबीजान्यवब्रह्मद्विषोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे प्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायदाक्षी स्तनवर्णमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं समस्तदेववनिता लोकैकदीपाङ्कुरा श्रीमन्मलकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौभाजमभीतिमुद्रां करेर्वहतीं कमलासनस्तां कोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं नमो देव्यै महादेव्यै शिवायै सततं नमः प्रकृतिभद्रायै नियता प्रणता स्मृता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके त्र्यम्बके देवे नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मीः प्रचोदयात् भूमिर्भूम्ना इक्षं महित्वा उपस्थेने देव्यदिते किमन्नाद नाद्यायादते आयङ्गा प्रश्निरक्रमेत स नन्मातरं पुनः त्रिपुंशस्थमविराजति वाक्पतङ्गाय शिश्रिये तस्य प्राणादपानन्तश्चरति रोचना क्रुद्धः परातवा मन्यता यदवर्त्या तत्तव पुनः स्वोद्दीपयामसि मन्य आदित्या विश्वे तद्देवा वसवश्च समाभरन् महे
ज्योतिर्जुषतामाज्यन्विच्छिन्नं यज्ञकं समिमं ददातु बृहस्पतिस्तनुता विमन्ना विश्वे देवा इह मादयन्ता मेदिने देवे वसुन्धरा स्याद्वसुधा देवे वासवे ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः हिरण्यगर्भिणे देवे प्रसोदरे सतने सत्यायने सीता रुद्रवते सावित्रे अनादेवे मह्यङ्गे महोद्धरणे महोध्यतिष्ठतो शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नीभ्यापिने सरसिज इह वायुमते जलशयने कर्मणर्यज्ञने बृहस्पतिरुत्थामदानि सकुंसिषद्विश्वे देवास्तोत्सवा च प्रथिमा धर्मा माहि पुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमतिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकुं शुश्रूषेण्या मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः आनन्दराजाय सर्वस्वमोतिरात्रमुत्तमहर्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं चेति यस्यानन्दानन्दभोगोऽस्तु दैव्यानन्दानन्दभोगो अस्तु पद्मप्रिय स्वस्ति न इन्द्रो वृद्धश्रवाः पूजा विश्ववेदा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरमूर्तये नमो नमः श्रीमन्महागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनेजं समर्पयामि अभिवस्त्रास्वसनान्यर्षाभिधेनो सुसुकाः पूजमानः अभिचन्द्रावर्तवेनो हिरण्याभ्यश्वान् रथिनो
सहस्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यच्छायं पुरस्तादो आयुष्यमग्र्यं प्रतिमं च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतं समर्पयामि गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणी ईश्वरेकं सर्वभूतानां तामेवोपक्वये श्रियं गन्धान् धारयामि आजनेते पराजने दूर्वारोहन्तु पुष्पिनी हृदाश्च पुण्डरीकाणि समुद्रस्य गृहायिमे करणार्थं गन्धस्योऽपि रक्षतान् समर्पयामि अहिरे भोगैः परिहेति बाहुं जायाहेतिं शुभानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितावधीरविश्वन्तो नमसा विधेमते नासिकायै नमः अवतत्य धनुस्वगं सहस्राक्षशते सुधे निशेर्यहल्यानां मुखा शिवो नः सुमना भवा मुखाय नमः नीलग्रीवाशितिगन्धा शर्वादाक्षमाचरा तेषाकं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवाचितिकण्ठादिवगो रुद्रा उपश्रिताः तेषाकं सहस्रयोजने वधन्वानि तन्वसे उपकण्ठाय नमः अश्वायुधाय नातताय दृष्टवे उभाभ्यामुदते नमो बाहुभ्यान्तपदन्वने बाहुभ्यां नमः या ते हेतिर्मेढुष्टमहस्ते बभूवते तनोः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिनः तेषाकं सहस्रयोजने वदन्वानि तन्मसि हस्ताभ्यां नमः सद्यो सदाशिवो कनिष्ठिकाभ्यां नमः वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षिणकेभ्यो नमो विचिन्वत्केभ्यो नमः निरहतेभ्यो नमः मीवत्केभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः पृष्ठाय नमः सक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कक्षाभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पार्श्वाभ्यां नमः चन्दनकवर्धिनो विचर्यो वानवागम्बुदा अनेशन्नस्येषव आभुरस्य निसङ्गतिः य नमः हिरण्यगर्भस्समवर्तदाग्रे भूतस्य जातः पतिरेक आसेत् सदाधारपृथिवीन्द्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः दुष्टमः शिवतमः शिवो नः सुमना भव विज्यन्दनः कृत्रिं वसान आदरपिनाकं बिभ्रदागैः नमः भूतानामधिपति రియల్ ఎస్టేట్ రంగంలో నమ్మకానికి మారుపేరుగాంచిన సంస్థ ఎస్ఎస్ స్వర్ణ వెంచర్స్ సొంతింటి కలను సాకారం చేసేందుకు అన్ని రకాల హంగులతో అతి తక్కువ ధరలో ఫ్లాట్లు అందజేస్తున్న సంస్థ ఎస్ఎస్ స్వర్ణ వెంచర్స్ కీసర నుండి భోగారం వెళ్ళు రహదారిలో ప్రశాంత వాతావరణంలో 6 ఎకరాల విస్తీర్ణంలో ఫ్లాట్లను అందుబాటులోకి తెచ్చింది ఎస్ఎస్ స్వర్ణ వెంచర్స్ అన్ని సౌకర్యాలు అతి చేరువలో అతి తక్కువ ధరలో అందరికీ అందుబాటులో గల ఈ అవకాశాన్ని వినియోగించుకునేందుకు వెంటనే సంప్రదించండి మంచి ఫ్లాట్లను ఎంచుకోండి ప్లీజ్ కాంటాక్ట్ 9030232291 మరియు 9491374736 तया विशिकासक्कपर्तिनः तेषां सहस्रयोजने वधन्वानि धन्वसे पादाभ्यां नमः अध्यवोत् विद्यन्ति पात्रे शिवपदो जनानो तेषां सहस्रयोजने वधन्वानि तन्मसि
सशिराजातवेदाः अक्षरम् परमम् पदम् वेदानागुम् शिरौत्तमो जातवेदसे शिरसि माता ब्रह्मभोर्भुवस्सु वरोम् अपानाय नमः मानो मान्दमुदमानो अर्भकम् मानौक्षन्तमुदमानवुक्षितो मानवदे पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः नमः ये च ते रुद्रभागस्तुञ्जुहस्वतेनावसेन परो मूजवतोतीक्ष्यवत धन्वापि नाकहस्तकृत्तिवासाः जानुभ्यान्नमः पुंसश्चित्स्वपाहुषिभ्योर्धन्वा प्रतिहिता विरस्ता रक्षोः पित्रागमपबाधमानः नमः विश्वम्भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वोऽख्येष रुद्रस्तस्मै रुद्राय नमोऽस्तु गुल्फाभ्यान्नमः कथाम् पथिरक्षजैडभृदायव्युतः तेषाकम् सहस्रजो जने बधन्वानि तन्मसि नमः अध्यवोचदधिवक्ता प्रथमो दैव्याभिषक अहेगश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेषुजे अधोजे अस्य सत्त्वानो हन्तेभ्यो करम् नमः तृतीयनेत्राय नमः धन्वनस्त्वमुभयोरात्निजोर्जाम् याश्च ते हस्तैषवः पराता भगवो वप अस्त्राय फटो ययेतावन्तश्च भूयागुंसश्च दिशा रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि धन्वसे इति दिग्बन्धः ॐ नमो भगवते रुद्रायेति नमस्कारण्यसेतो ॐ मूर्ध्ने नमः नासिकायै नमः ॐ ललाटाय नमः मुखाय नमः गङ्कण्ठाय नमः हृदयाय नमः दक्षिणहस्ताय नमः वामहस्ताय नमः द्राम्नाभ्यै नमः पादाभ्यां नमः सत्याजातम् प्रपद्यामि सत्याजाताय वै नमो नमः भवे भवेनातिभवे भवस्वमान् भवर्भवाय नमः पादाभ्याम् नमः देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊर्ध्वमध्यमाभ्याम् नमः एभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मूर्ध्ने नमः अस्य श्रियं स गायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छिन्दः हं बीजं सह शक्तिः सोऽङ्कीलकम् आत्मप्रसादसिद्ध्यर्थे हं सन्न्यासध्यानजपे विनियोगः हंसामङ्गुष्ठाभ्याम् नमः तर्जनीभ्याम् नमः हंसो मध्यमाभ्याम् नमः हंसैमनामिकाभ्याम् नमः हंसौं कनिष्ठिकाभ्याम् नमः हंसः करतलकरपृष्ठाभ्याम् नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषट् हंसैं कवचाय हंसोन्नेत्रत्रयाय वौषट् सहस्राय फटो दोर्भवस्वरमिति दिग्बन्धः ध्यानम् समागमस्तम् गगनादिशून्यम् चिद्रूपदीपम् तिमिरापहारम्
पश्यामि ते सर्वजनान्तरस्थं नमाम्यहं तं परमात्मरूपं देह देवालय प्रोक्त जीव देवः सनातनः चिदेतज्ञाननिर्माल्यं सोऽहं भावेन पूजये हंस परमहंसोऽहं हंसोऽहं हंसः हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंसहं चेति यो ब्रूयातं सो नाम सदाशिवः एवं न्यासविधिं कृत्वा तदसम्पुटमारभे इन्द्रादीन् दिक्षु विन्यस्य ॐ भूर्भुवस्सुवः ॐ त्रातारमिन्द्रममितारमिन्द्रगुं हवे हवे सुहगुं शोरमिन्द्र हुवेनु चक्रं पुरोहोतमिन्द्रगस्वस्ति नो मघवाधात्रिन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वर्णस्य विद्वान् देवस्य हेडोवयातिष्ठाः यशिष्वावन्नितमुश्चोजुजानो विश्वाद्वेषाकृप्रमुज्ञस्मतो ॐ नमो भगवते रुद्राय नं वोम् आग्ने दिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ सुगन्धपङ्खामभयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्येनमभ्ययुञ्जन्त देवाः तदस्रजित्रकं हविषायजाम ॐ नमो भगवते रुद्राय ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ भम् असुन्वन्तमयजमानमिच्छस्तेनश्चेत्यान्तस्करस्यान्वेषे अन्यमस्मदित्य साधयित्या नमो देवे नृते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं वों निर्दिदिग्भागे निरतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वर्णे हवोद्यर्शकुं समान आयुप्रमोचीः ॐ नमो भगवते रुद्राय गम् ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वम् आनो नियुद्धिश्चिदिनीभिरध्वरकुं सहस्रिणीभिरुपयाहि यज्ञम् वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं वों वायुदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ तें वयगुं सोमौ व्रते तव मनस्तनूषु बिभ्रतः प्रजावन्तो सीमहे इन्द्राणि देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं तमीशानं जगतस्तस्तु सरस्वतीं धियञ्जिन्वमवसे होमये वयं पूषा नो यथा वेदसामसत्रुते रक्षिता पायुरब्धस्वस्तये ॐ नमो भगवते रुद्राय ऋं वों ईशानदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ प्रां अस्मे रुद्रामीहना पर्वतासो वृत्रहत्ये बर्हूतो सजोषा यशंसते स्वते धायि वज्र इन्द्रज्येष्ठ अस्मान् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिविभवानुक्षरा निवेशने इच्छानः शर्म सप्रथाः ॐ नमो भगवते रुद्राय यं वोम् अथो दिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ त्रातारमिन्द्रममितारमिन्द्रगुं हवे हवे सुहगुं शोरमिन्द्रो
हुवेन शक्रुं परोदमिन्द्रग्रस्वस्ति नो मघवाधात्रिन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ ललाटस्थाने पूर्वदिग्भागे पशुपतये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तन्नो अग्ने वर्णस्य विश्वान् देवस्य हेडो वयासि ज्येष्ठाः ज्येष्ठो वह्नितमश्रोषशानो विश्वाद्वेषाकुंसे प्रवृत्म्यस्मतो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय नमो नेत्रयोस्थाने आग्ने दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्येनमभ्यषञ्चन्त देवाः तदस्तचित्रकुं हविषाय याम नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ नेत्रयोस्थाने ॐ कर्णयोस्थाने दक्षिणदिग्भागे शङ्कराय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असन्वन्तमेजमानमिच्छस्तेरस्येत्यान्तस्करस्यान्वेषि अन्यमस्मदित्यसादित्या नमो देवीर्नृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं मुखस्थाने निरुतिदिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा चास्ते यजमानो हविर्भिः अहेडमानो वर्णेह भोज्यर्जगुं समान आयुप्रमोचेः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं बाहुस्थाने पश्चिमदिग्भागे विश्वेशाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आलो निजुद्धिश्चितिनिभिरध्वरकं सहस्रिणीभिरुपयाहि यज्ञं वायो अस्मिन्नभिषिमादयस्वजूजं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं नासिकास्थाने वायुदिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोष बिभ्रतः प्रजावन्तो शीमहे इन्द्राणि देवे सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो శివగాయత్రి ఎంటర్ప్రైజెస్ డిస్ట్రిబ్యూటర్స్ ఫర్ సబ్మెర్సిబుల్ పంప్స్ మీ గృహ వ్యవసాయ పారిశ్రామిక నీటి అవసరాలకు స్పైరన్ మరియు కోర్సా సబ్మెర్సిబుల్ పంప్స్ మరియు డిస్ట్రిబ్యూటర్స్ ఫర్ వాటర్ సాఫ్ట్నర్స్ హిమజల్ ఆర్వో ప్లస్ ఆల్కలైన్ వాటర్ ప్యూరిఫైర్స్ శివగాయత్రి ఎంటర్ప్రైజెస్